कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अथ द्वितीयोऽध्यायः सञ्जय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणं विषीदन्तविदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैव्यमास्मगमः पार्थ उपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा परिसूदन गुरू न हवा ही महाुभावान्ेय भोक्त भैक्ष्यमी ह लोके हवाथ कामस्त गुरु निहैव भुंजीय भोगा प्रतिथा न चैतम कतरन्नो करीयो यद्वा चेम यदि वा नो चेयु या नजी न जिजी विषास्ते स्थिता प्रमुखे धातराष्ट्र कापण्यदोषोपहत स्वभा पृछा यत्र यस्यां निश्चितं ब्रोहितन्मेषस्यस्तेहं शाधिमां त्वं प्रपन्नं नहि प्रपश्यामि ममा पनुद्याद्य चोकमच्छोषणम इंद्रियाणां अवाप्य भूमा वसपत्नृद्धं राज्यं सुराणां अपि चाधिपत्यं संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परंतप नयोत्स्य इति गोविंदं उक्त्वा तुष्णीं तमुवाच ऋषिकेश प्रहसारत सो्ये विषीदंत वचह श्रीभगवाच अशोच्यानन्वशोचस्व प्रजावाद भाषसे गतासु न गतासूं नाशोचंति पंडिता नेवाहम जातुनासं नम ने मे जना न च न भाईषे वयमत परम देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षस्व भारत यं हि यं हिन व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते ना सतो विद्यते भावो ना भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युद्धस्वभारत ये वेत्ति हतां मनते हतम उभौ तौ न विजानी तो हन्ति हांति न हनते न जायते म्रियते कदचिन्ना भूत भविता न भूयः अजो नित्य यम पुराणो न हनते हन्यने शरी वेद विनाशि निज्ययम कथम स पुर घातयति घातिक वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयम् अक्लेद्योशोऽस्य एव च नित्यः सर्वगतः स्थाणोरचलोऽयं सनातनः अव्यक्तो यमचिन्त्यो यम अविकार्यो यम उच्यते तस्मादेव विदित्वैनम नानुशोचितुमरहसि अथ चैनम नित्यजातम नित्यं वा मन्यसे मृतम महाबाहो नैवं शोचितुमरहसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्माद् परिहार्येऽर्थे न शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र परिदेवना आश्चर्यवत् पश्यति कश्चितेनम् आश्चर्यवत् वदति तस्हैव चान्यः आश्चर्यवत् चै नमन्ष्यनोते श्रत्वा प्येनं वेदना चैव कश्चित देही नित्यमवद्यो देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि यत्तुम शोचितुं मर्हसि स्वधर्ममपि चावेक्षो नविकंपितुं मर्हसि धर्म्याद्धियुद्धात्रेयो न्यक्षत्रियस्य न विद्यते यदिछया चोपन्न स्वर्गद्वार सुखि क्षत्रिया पाथ लभंते युद्धमीदृशम अथ चेत धर्म संग्राम न कश्यसी तत स्वधर्म कीर्तिम च हिवा पापम्वापयसी अकीर्ति चाप्भूता कथयिष्य व्यं संभात चाकीर्तिमरणादतिच्यते भयादृणादुपर मनते महारथा यूत् यासी लाघव अवाच्यवादांश बहून बदिष्य तवाहिता निंदव सामर्थ्यम तथो दुख तरु किं हतो वा प्राप्सि स्वर्ग भोक्षसे वही तस्मात्ति कौंते यो युद्धायो कृत निश्चय सुख दुखे समीकृत लाभालाभ जया जय तथो युद्धा युद्धस्व नैन नैव पापमसी एषा ते भीता सांख्ये बुद्धिर्योगे पिमा शृणु बुद्ध्यायुक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरुनन्दन बहुशाखा ह्यन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यपि पश्चितः वेदवादर्ताः पार्थ नान्यदस्ति दिवादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदानिस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन म कर्म फल हेतुर्मा ते संगोस्वकर्मि योगस्थ कुकर्मा संगम त्यक्वा धनंजय सिद्ध्य सिद्ध्यो समो भूत सम योग उच्यते दूरण ह्यवर कर्म बुद्धिगानंजय बुद्ध शरणं कृपाण फल हेतव बुद्धियुक्त तस्माद् योगाय तस्मागा योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधी किं कीम प्रभाषेत किमासीत व्रजेत किं श्रीभगवाच प्रजहति यदा सर्वान पार्थ मनोगतान आत्मनेमना स्थित प्रज्ञोच्य दुखे स्वुद्विग्न मना सुखेशो विगतस्पृह भीतरागभय क्रोध स्थितधीमुन्यते यने तत्प्राप्य शुभाशुभ नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषयापि निवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्पाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान्पुंसः सहसङ्गस्तेषूपजायते संगात सञ्जायते कामः कामात् क्रोधो भिजायते क्रोधात् भवति सम्मोहः संगोहा सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तैस्तु बश्यानिन्द्रियैश्चरन् आत्मवश्यैरविधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य नाचा न युक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यां जागृतिसंयमी यस्यां जागृतिभूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वेश शान्तिमाप्नोति न कामकामि विहाय कामान्यः सर्वान् पुमां सरति निःस्पृहा निर्ममो निरहङ्कारः शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थनैनां प्राप्यपि मुह्यते स्थित्वास्यामन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति ॐ तत्सदिति श्रीपद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोत्सवः श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः हरिः ॐ